पूजयामि। स्वामी कार्तिकेय नमः कार्तिकेयम् आवाहयामि स्थापयामि पूजयामि। कुबेराय नमः कुबेरम् आवाहयामि स्थापयामि पूजयामि। कीर्तिमुखाय नमः कीर्तिमुखम् आवाहयामि स्थापयामि पूजयामि। सर्पाय नमः सर्पम् आवाहयामि स्थापयामि पूजयामि। कच्छपाय नमः कच्छपम् आवाहयामि स्थापयामि पूजयामि। भगवती श्री साम्ब सदाशिव ध्यानं दक्षिणहस्ते गन्धं बिल्वपत्रं गृहीत्वा ध्यानम्। ॐ आत्मा त्वं गिरिजामती सहचरा प्राणा शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधि स्थितिः संसारः पदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरौ यद्यत् कर्म करोमि तद्यदखिलं शम्भो तवाराधनम्। ध्यानार्थे बिल्वपत्राणि समर्पयामि। भगवते श्री साम्ब सदाशिवाय नमः। ॐ मनो ज्योतिर्जुभतामास्य बृहस्पतिनमिमन्तनो त्वरितं येन गुंसमिमं दधातु। विश्वे देवा संयमादयन्तामो प्रतिष्ठा प्राणप्रतिष्ठां समर्पयामि। भगवते श्री पार्थिवलिङ्गाय नमः। शिवपरिवारेभ्यो नमः। अथ न्यासः। ॐ नमः शिवाय अंगुष्ठाभ्यां नमः। ॐ नमः शिवाय तर्जनीभ्यां नमः। ॐ नमः शिवाय मध्यमाभ्यां नमः। ॐ नमः शिवाय अनामिकाभ्यां नमः। ॐ नमः शिवाय कनिष्ठिकाभ्यां नमः। शिवाय शीर्षे स्वाहा। ॐ नमः शिवाय शिखाय वखड। ॐ नमः शिवाय कवचाय हों। ॐ नेत्र ॐ नमः शिवाय नेत्राय वखड। ॐ नमः शिवाय स्त्राय फट। स्नानम्। ॐ पाद्यमर्घ्यमाचमनीयं सर्वाङ्गेषु स्नानीयं जलं समर्पयामि। भगवते श्री पार्थिवलिङ्गाय नमः। देवसिद्ध्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पोषणो हस्ताभ्यां भगवते श्री पार्थिवलिङ्गाय नमः। स्नानीयं जलं समर्पयामि। पयस्नान। ॐ मा पयः पृथिव्यां पयो खदेघुपयो दिव्यान्तरिक्षे पयोधाः पयस्वतिः प्रदिशः तन्तुमस्यं मा भगवते श्री पार्थिवलिङ्गाय नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। भगवते श्री पार्थिवलिङ्गाय नमः। रामेश्वरनाथाय नमः। दधिस्नानम्। ॐ मा दधिद्रावणो अकारिकं विष्णोरसुस्य वाजिनः सुरभिनो मुखाकर्त्रण आयुगुं घृतारिकत भगवते श्री पार्थिवलिङ्गाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। घृतस्नानम्। ॐ मा घृतं मिमिक्षे घृतमस्य जोनि घृते श्रितो घृतमस्य धाम्मा अनुपधमावह मादयस्व स्वाहा घृतं मृगो वक्षि हव्यं मा भगवते श्री पार्थिवलिङ्गाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। मधुस्नानम्। ॐ मां मधुवातारितायते मधुक्षरन्ति सिन्धवः मार्ध्वीर्णः सन्त्वोखदेः मधुरक्तमुतोखसो मधुमत्पार्थिवगो रजः मधुद्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमास्तु सोर्जः मार्ध्वीर्गावो भवन्तु नः। भगवते श्री पार्थिवलिङ्गाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। शर्करा स्नानम्। ॐ मा अपागुणसमुद्वयसगुं सूर्ये सन्तगुं समाहितं मा अपागुणससजो रसस्त्वम्बो गृह्णामि तमोपयामगृहीतो सेन्द्राय द्वादुष्टं गृह्णामि खते योनिरिन्द्राय द्वादुष्टतमं मा भगवते श्री पार्थिवलिङ्गाय नमः। शर्करा स्नानं समर्पयामि। शर्करा स्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। भगवते श्री पार्थिवलिङ्गाय नमः। पञ्चामृतस्नानम्। ॐ मा पञ्चनद्यः सरस्वतीमपीयन्ते स्रोतसः सरस्वती तु पञ्चधासो देशे भवत्सरिता पञ्चामृतस्नानं समर्पयामि। भगवते श्री पार्थिवलिङ्गाय नमः। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। ततः गन्धोदकस्नानम्। ॐ मा अगुंसुनाते अगुंसुः वृजतां परुघा परुः गन्धस्ते सोमवतु मदाय रसो अच्युतः भगवते श्री पार्थिवलिङ्गाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। तथा भस्मस्नानम्। ॐ मात्रायुगं जमदग्नेः रश्मिसद्रायुगं मा जन्देवे गुद्रायुगं तन्नो सुद्रायुगं मा भगवते श्री पार्थिवलिङ्गाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोदकस्नानान्ते शुद्धोदकस्नानं जलं समर्पयामि। ततः सुगंधिद्रव्य स्नानम्। ॐ मा त्र्यम्बकं ददामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनामृतोर्मुक्षीयमामृतात्। भगवते श्री पार्थिवलिंगाय नमः। सुगंधिद्रव्य स्नानं समर्पयामि। ततः शुद्धोदक स्नानं जलं समर्पयामि। ततः महाभिषेकः। ॐ भुः ॐ भुवः ॐ स्वः ॐ मा नमस्ते रुद्रमान्यवहुतोतैधवे नमः। बाहुव्यमुदते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनीतया नस्तन्वासन्तमया गिरिसन्ताभिचाकसीयामि घोगिरिसन्तस्ते विरुर्गस्तवे शिवाङ्गिरिद्रतां कुर्माहि घोंसेः पुरुषं जगदः शिवेन वचसा त्वां गिरिसाक्षा वदामसि यथा नः श्रमिजदैक्ष्मगुं सुमना सता अद्यवोतरधिवक्ता प्रथमो देव्योऽभिषका अहिंस सर्वादं भयन्त सर्वा सजातु धन्यो धराचिः पराशुवासो यस्ताम्रो अरुणौतो बृहो सुमङ्गलः जयचेन गुं रुद्राभितो दिक्षुश्रिताः सहस्रसौ वैगारुभैरैमहे असोजो वज्रपतिनीलग्रीवो विलोहितः उतेनं गोपादृशन्नुदहार्यः सदृशो प्रणयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेरुके अधोजीयस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वन्तो वयोराग्न्योर्यां माया सतयते गवः पराता भगवो वप विजयन्धनुः खवर्धिनो विशल्य बाणवा उत अनेशन्यसजाय खवावुर्सरिगङ्गदिः जाते हेतिर्मेढु नमस्ते बभूवते धनुः तयास्मान् विश्वतस्तमया परिभुजा परिते धन्वनो हेतिर्स्वाभ्रणतु विश्वतः अतो यैखुदिस्तवारे अस्मान्निधेहि तं मा अवदत्य धनुष्वगुं सहस्राक्षसते खुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भवा नमस्तायुधाय नातताय कृष्णवे उभाभ्यामुतते नमो बाहुव्यन्तव धन्वने मानो वहन्तमुतमानो अर्भकं मानौक्षन्तमुतमानौक्षितं मां मानवधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिकः मानसोकेतनै मान आयुजमानो गोकुमानो स्वीकुरीरिकः मानो वीरान्द्रभामिनो वधीरिकमिघ्वन्तः सदविद्वा हवामहे नमः। संभवाय च मयो भवाय च नमः। शङ्कराय च महेश्वराय च नमः। शिवाय च शिवतराय च त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनामृत्योर्मुक्षीयमामृता त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धना ऋतौक्षीयमामुतः शिवो नामास्वदितिस्ते पिता नमस्तेऽस्तु मामाहि पुंसेः निवर्तयाम्या युगेनाद्याय प्रजननाय राय स्वोखाय सुप्रजास्वाय सुवीर्याय। ॐ स्वः ॐ भुवः ॐ भूः महाभिषेकं समर्पयामि। भगवते श्री पार्थिवलिंगाय नमः। रामेश्वरनाथाय नमः। तथा शुद्धोदकस्नानम्। ॐ गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यता। भगवते श्री पार्थिवलिंगाय नमः। रामेश्वरनाथाय नमः। शुद्धोदकस्नानं जलं समर्पयामि। ततः वस्त्रोपवस्त्रम्। ॐ सुजातो ज्योतिषाम् ॐ मा वसोः पवित्रमसि सतधारं वसोः पवित्रमसि सहस्रधारं मा देवस्वा सविता पुनातु वसोः पवित्रेण सतधारेण सुद्वा कामधुच्छः वस्त्रं वस्त्रं समर्पयामि। भगवते श्री पार्थिवलिंगाय नमः। वस्त्रान्ते आचमनीयं जलं समर्पयामि। यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत् सहजं पुरुषात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। भगवते श्री पार्थिवलिंगाय नमः। यज्ञोपवीतं समर्पयामि। यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। गन्धचन्दनम् ॐ मा गन्धद्वारां दुराधर्षां नित्यपुष्टां करेशिनीं ईश्वरीं सर्वभूतानां तां योपभवे श्रियां। गन्धचन्दनं समर्पयामि। गन्धचन्दनान्ते अक्षतान् ॐ अक्षता ससुरा श्रेष्ठा कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाणां परमेश्वरा गन्धक्षतान् समर्पयामि। पुष्पं च पुष्पमालाम् ॐ माल्यादीनि सुगन्धीनि मालत्यादीनि विप्रभो मया ऋतानि पुष्पाणि पूजार्थं प्रतिगृह्यता। भगवते श्री पार्थिवलिंगाय नमः। पुष्पं च पुष्पमालां समर्पयामि। दुर्वाङ्कुरान् ॐ काण्डात् काण्डात् परो हन्ति परुखः परुगस्वरी एवानो दुर्वे प्रधनुसहस्रेण सतेन च ध्रुवाङ्कुरान् समर्पयामि। भगवते श्री पार्थिवलिंगाय नमः। ध्रुवाङ्कुरान्ते बिल्वपत्रम् ॐ नमो विल्मिने च कवचिने च नमो वर्मिणे च च वरुधिने च नमः। सुताय च सुतसेनाय च नमः। धुन्धव्याय च हनन्याय च विरोपत्रं समर्पयामि। भगवते श्री पार्थिवलिङ्गाय नमः। समीपत्रम् ॐ सन्नो देवीरभिषयापो भवन्तु प्रीतये सञ्जोरविस्रवन्तु नः। भगवते श्री पार्थिवलिङ्गाय नमः। समीपत्राणि समर्पयामि। अवीरं च गुलालम् ॐ मा अहिरिव भोगे हे प्रजेति बाहुं ध्यायामेतिं परिबाधमानः स नो विश्वा वयुनान् विद्वान् पुमान् पुमान् पुंसां परिपातु विश्वतः। अवीरं च गुलालं भस्मम् ॐ मात्रायुखं जमदग्नेः कस्यं सुद्रायुखं मा देवे भुद्रायुखं तन्नो सुद्रायुखं मा। भगवते श्री पार्थिवलिङ्गाय नमः। भस्मं समर्पयामि। सुगन्धिद्रव्यम् ॐ मा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात्। भगवते श्री पार्थिवलिङ्गाय नमः। सुगन्धिद्रव्यं समर्पयामि। धूपमाघ्रापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षाल्य नैवेद्यम् ॐ मा अन्नपतेन स्यनोदिशरमेव स्वस्मिनः प्रभृदातारं तारिकौर्जन्नो देहि सञ्च दुष्पदे। भगवते श्री पार्थिवलिङ्गाय नमः। नैवेद्यं नैवेद्यामि। नैवेद्यान्ते आचमनीयं जलं समर्पयामि। फलं मुखवासार्थे।